अस्य श्री स्वामी कवचस्तोत्रमन्त्रस्य सुव्रत ऋषिः, अनुष्टुप् छन्दः, श्री स्वामी समर्थ देवता, शङ्करराजेति शक्तिः, बाळाप्पा कीलकम्। मम सकलाभीष्टसिद्ध्यर्थं श्री स्वामी समर्थ महाराज देवता कृपा प्रसाद प्राप्त्यर्थं जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ ह्रूं शिखायै वौषट्। ॐ ह्रीं कवचाय हुं। ॐ ह्रूं नेत्रत्रयाय वौषट्। ॐ ह्रः अस्त्राय फट्। अथ ध्यानम्। भूमानन्द।